इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी सबलं प्रतिपादितवान् यत् भगवतः बुद्धस्य शिक्षाः न केवलं प्रासंगिकाः अपितु अद्यतने विश्वे अत्यावश्यकरूपेण स्थिताः सन्तीति। भारतीय जनता पार्टीति दलस्य वरिष्ठो नेता नायब सिंहः अद्य द्वितीयवारं हरियाणायाः मुख्यमन्त्री पदाय शपथवचनं स्वीकृतवान्। त्रयाणाम् अफ्रीकीय देशानां यात्रायाः तृतीये अन्तिमे च चरणे राष्ट्रपतिः द्रौपदी मुर्मुः अद्य मलावी देशं प्राप्नोत्। रेलयानेषु अग्रिम आरक्षणस्य विद्यमान समयावधिं 20+100 दिवसात् 60 दिवसान् यावत् न्यूनीकर्तुं रेलमन्त्रालयेन निर्णयो निर्णीतः। भारत ऋतु विज्ञान विभागेन संभावना प्रकटिता यत् केरल, कर्णाटक, माहे, लक्षद्वीपेषु आगामिनं 5 दिनं यावत् अतिवृष्टिः भविष्यति। अपि च ISSF लक्ष्यभेद प्रतिस्पर्धायाः विश्वचषक द्वन्द्वस्य अन्तिमचक्रे भारतस्य अनन्तजीत सिंहः पुरुषाणां स्कीट प्रतिस्पर्धायां कांस्यपदकं समर्जितवान्। इदानीं वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी सबलं प्रतिपादितवान् यत् भगवतः बुद्धस्य शिक्षाः न केवलं प्रासंगिकाः अपितु अद्यतने विश्वे अत्यावश्यकरूपेण स्थिताः सन्तीति। श्रीमोदी अग्रे कथितवान् यत् भारतेन विश्वाय युद्धः नैव अपितु बुद्धः प्रदत्तः। अनेन समुदीरितं यत् समग्र विश्वं भगवती बुद्धे समाधानं मेलिष्यति न तु युद्धे। प्रधानमन्त्री अद्य नवदिल्ल्याम् अन्ताराष्ट्रिय अभिधम्म दिवसावसरे अथ च पाली भाषां शास्त्रीभाषात्वेन मान्यता प्राप्ते समायोजिते समारोहे भगवन्तं बुद्धम् आधृत्य इमानि वक्तव्यानि कथितवान्। मैं आज अभिधम्म पर्व पर पूरे विश्व का आह्वान करता हूं, बुद्ध से सीखिए, युद्ध को दूर करिए, शांति का पथ प्रशस्त करिए, क्योंकि बुद्ध कहते हैं नत्थि सन्ति परम सुखम, अर्थात शांति से बड़ा कोई सुख नहीं है। प्रधानमन्त्रिणा अत्रावसरे प्रोदीरितं यत् भाषा, साहित्य, कला, आध्यात्मिकताः एव सांस्कृतिकस्तम्भत्वेन कस्मैश्चिदपि देशाय अभिज्ञानं विनिर्माति इति। अद्य यदा देशः विकासपथि अग्रे संवर्धमानो विद्यते तावत् तस्य मूल्यानि आत्मसम्मान, आत्मविश्वास, स्वाभिमानैः सह गहनतया संलग्नानि सन्ति। श्रीमोदिना पुनः प्रत्यपादयत् भारतेन परिवर्तनकारिणी यात्रा समारब्धा या अमृतकालरूपेण ज्ञायते, अपि च या हि 47+200 वर्षं यावत् प्रचलिष्यति। श्रीमोदिना केन्द्रप्रशासनेन पालीभाषायाः शास्त्रीयभाषायाः रूपेण प्रदत्त मान्यता अपि प्रशंसिता। इस वर्ष अभिधम्म दिवस के आयोजन के साथ एक ऐतिहासिक उपलब्धि भी जुड़ी है। भगवान बुद्ध के अभिधम्म, उनकी वाणी, उनकी शिक्षाएं, जिस पाली भाषा में ये विरासत विश्व को मिली है, इसी महीने भारत सरकार ने उसे शास्त्रीय भाषा का दर्जा दिया है। पाली भाषा को शास्त्रीय भाषा का ये दर्जा, पाली भाषा का ये सम्मान भगवान बुद्ध की महान विरासत का सम्मान है। भारतीय जनता पार्टीति दलस्य वरिष्ठो नेता नायब सिंहः अद्य द्वितीयवारं हरियाणायाः मुख्यमन्त्री पदाय शपथवचनं स्वीकृतवान्। हरियाणायाः राज्यपालेन बण्डारू दत्तात्रेयेण पंचकुलायां तस्मै शपथवचनं आकारितम्। मैं नायब सिंह सैनी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा। मैं हरियाणा राज्य के मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगा। एतस्मिन् शपथवचन समारोहे प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य भाजपेति दलस्य अनेके नेतारः उपस्थिताः आसन्। श्री सैनी इत्यमुं समेत्य 13 विधायकाः राज्यपालस्य दत्तात्रेयस्य उपस्थितौ शपथवचनानि स्वीकृतवन्तः। त्रयाणाम् अफ्रीकीय देशानां यात्रायाः तृतीये अन्तिमे च चरणे राष्ट्रपतिः द्रौपदी मुर्मुः अद्य मलावी देशं प्राप्नोत्।
भारतस्य राष्ट्रपतेः मलावी देशस्य एषा प्रथमा यात्रा अस्ति। आगमनसमये राष्ट्रपतेः अत्यन्तम् उत्साहपूर्वकम् औपचारिकं स्वागतं जातम्। मलावीदेशे राष्ट्रपतये द्वैपाक्षिकी प्रतिनिधिस्तरीया च सभा आयोजिता तथा च भारतीय प्रवासिभिः सह साकम् एषा संवादं कृतवती। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रेलयानेषु अग्रिम आरक्षणस्य विद्यमान समयावधिं 20+100 दिवसात् 60 दिवसान् यावत् न्यूनीकर्तुं सर्वकारेण निर्णयः कृतः। रेलमन्त्रालयेन एकस्मिन् परिपत्रे आगामी मासस्य प्रथमदिनात् आरभ्य नूतनः नियमः प्रवर्तयिष्यते इति उक्तम्। परन्तु अस्मिन् वर्षे अक्टूबर मासस्य 31 दिनाङ्कपर्यन्तं कृतानि सर्वाणि आरक्षणानि अक्षुण्णानि एव भविष्यन्ति। केन्द्रीय सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनः प्रावोचत् यत् जनानां पार्श्वे उचित सूचनायाः गुणवत्तायुतानां सामग्रीणां च प्रसारणं प्रसारकाणां कर्तव्यमस्ति इति। डॉ मुरुगन इत्ययम् अद्य नवदिल्ल्यां इंडिया मोबाइल कांग्रेस इत्यस्मिन् प्रसारणक्षेत्रे उदीयमानेषु साधनेषु आयोजिताम् एकां संगोष्ठीं सम्बोधितवान्। असौ भविष्याय नवीन प्रौद्योगिकीनां महत्वं प्रसारणं च उल्लिखितवान्। श्रीमुरुगनः अकथयत् यत् केन्द्रीयमन्त्रिमण्डलेन साम्प्रतिके समये 34,200 नगरेषु 30,700 नवीनान् निज रेडियो इति वाहिनीं स्थापयितुं स्वीकृतिः अपि प्रदत्ता। अद्य समग्र देशस्य विभिन्नेषु भागेषु वाल्मीकि जयन्ती आमान्यते। अयं दिवसः रामायण काव्यस्य रचयितुः वाल्मीकिनः जन्मजयन्त्यवसरे परिपाल्यते। महर्षिः वाल्मीकिः संस्कृतभाषायाः आदिकवित्वेनापि अभिज्ञायते। अत्रावसरे शोभायात्राः अपि आयोज्यन्ते। उत्तरप्रदेशे अनेकेषु जनपदेषु मण्डलेषु च आदिकवेः सम्माने सांस्कृतिक कार्यक्रमाः अपि आयोजिताः। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च अत्रावसरे महर्षिणः वाल्मीकेः जन्मजयन्त्यवसरे जनेभ्यः शुभकामनाः प्रदत्तवन्तः। युगान्तकारिणी निर्णये सर्वोच्च न्यायालयेन असम अकोर्ड इति सन्धिपत्रस्य संस्तुतौ नागरिकता अधिनियम 1955 इत्यस्य उपबन्धस्य 6(अ) इत्यस्य संवैधानिकता स्वीकृता। अयम् उपबन्धः असम अकोर्ड इत्यस्यालोके 85-19 वर्षे आगतोऽस्ति, यो असमराज्ये केभ्यश्चित् प्रवासी जनेभ्यः नागरिकतायाः प्रतिमानं निर्धारितं करोति इति। भारतस्य मुख्य न्यायाधीशेन न्यायमूर्तिना DY चन्द्रचूड इत्यनेन 5 न्यायाधीशात्मकस्य संवैधानिक पीठस्य अध्यक्षरूपेण अयं निर्णयः श्रावितः। केन्द्रीय मार्ग परिवहन राज्यमन्त्री नितिन गडकरी उक्तवान् यत् सर्वकारः अल्ट्रा एन्फोर्समेंट कांक्रीट इति विनिर्माण प्रौद्योगिक्याः उपयोगेन सेतुनिर्माणस्य, मेट्रो परियोजनायाः निर्माणस्य च व्यये चतुर्थभागस्य अपचितिं प्राप्तुं प्रयासरतो विद्यते। एषा विनिर्माण प्रौद्योगिकी मलेशिया देशतः समनुकूलिता अस्ति। श्री गडकरी नवदिल्ल्यां नीत्यायोगेन आयोजितस्य अन्ताराष्ट्रिय मेथानॉल सम्मेलनस्य उद्घाटनानन्तरं प्रवदन् आसीत्। भारतर्तु विज्ञान विभागेन संभावना प्रकटिता यत् केरल, कर्णाटक, माहे, लक्षद्वीपेषु आगामिनं 5 दिनं यावत् अतिवृष्टिः भविष्यति। तत्रैव तमिलनाडु, गोवा, पुदुचेरी, तटीयान्ध्रप्रदेशेषु च अग्रिमसप्ताहे वृष्टिः सम्भाविता अस्ति इति। ISSF लक्ष्यभेदक प्रतिस्पर्धायाः विश्वचषकद्वन्द्वस्य अन्तिमचक्रे भारतस्य अनन्तजीत सिंहः स्कीट फाइनल शॉटगन इत्यस्यां प्रतिस्पर्धायां कांस्यपदकं समर्जितवान् इति वार्ताः।